च शास्त्राणां च उपस्थित शरीर उपस्थित विरोधेन विरोधेन चतुर्वर्ग चतुर्वर्ग प्राप्ति प्राप्ति पूर्वक पूर्वक निर्घिन निर्विघ्न दया सकल शास्त्र सकल शास्त्र ज्ञान प्राप्ति काम ज्ञान प्राप्ति कारणं सांग सांग स्ववाहन सांग सवाहन सपरिवाराय सपरिवाराय भगवत्या भगवत्या श्री सरस्वती देव्या श्री सरस्वती देवा देव्या देव्या पूजना नींद अबै छै एकरा तऽ। पूजना हम पूजना करिक्षे। करके उसको वहाँ साइड में रख। हाँ। ऊपर ऊपर। अच्छा तो धीरे आगे धीरे अब जल ले, जल लो। एक मिनट रुको। जल। इसको ऐसे पकड़ रखा। 11 टका सुपारी टुटले तऽ चलू यहाँ संकल्प में यहाँ दै छै ने 11 टका। दऽ दियौ ने। ओम शुक्लान ओम शुक्लां ब्रह्म विचार ब्रह्म विचार परमाज्ञा स्मार पराद्य जगद्व्यापिनी जगद्वानी जगद्व्यापिनी जगद्व्यापिनी बीना पुस्तक वीणा पुस्तक धारणी धारणी भयदान वेदांत जाड्या अंधकार पहम जान्य खान अंधकार अहम पहम हस्ते हस्ते स्फाटिक मालिकां स्फाटिक पर्णं मालिकां मालिकां विद्धतिं विद्यतिं पद्मासने पद्मासने संस्थिता संस्था वन्दे तां वन्दे तं परमेश्वरी परमेश्वरी भगवती भगवती बुद्धिप्रदान बुद्धिप्रदान शारदां। शारदां। उसको वहां पे रख। अब अगला अक्षत ले हाथ में, वो थाली को सामने में रख, उसमें पूजा होगा। ये ऐसे अक्षत ले, मैंने अक्षत लेना सिखा दिया था मैंने। ऐसे लिया जाए, इससे पकड़ा जाता है, इसमें पता है, इससे पकड़ ऐसे उस रुक जा लाइव। अच्छा दिया हाथ ऐसे ऐसे करके लो तब देते हैं। पूजा करके चले। ओम सूर्यादि यहाँ यहाँ पे देना है, यहाँ पे देगा सूर्य का पूजा करेगा तो यहाँ पे ये सबका अलग अलग पूजा चलती रहेगा, ठीक है ना। चानन कहाँ है? ऋषि और दूध सब तोड़ने लगे, ठीक है। और मनीष निकला क्या? और थोड़ा सा ऐसे डालना। ओम अधि अधि ओम ओम सूर्यादि सूर्यादि नवग्रह नवग्रह या गच्छ यागच्छ या तिष्ठत्या यस्तिष्ठित्या तिष्ठा डालो। हाँ। अब उसके बाद ये लो खींचे, डाल लो। ये पकड़ो ना अर्धा अर्धा से जल लो। ऐसे नहीं, इसकी उंगली यूज कर। हाँ। एहिमे समझ नहीं होइ छै, एहिमे तऽ कोनो सब पकड़ै छै, खाली चाननमे एहिसँ होइ छै। भऽ गेलै, ठीक है। हम दैया एतानि एतानि पाद्याद पाद्याद पादार्घ आचमन्य आचमन्य स्नान्य स्नान्य पुनराचमन्य पूर्णांशोचन्य पुनराच पूर्णाच चाम्यानि चम्यानि ओम ओम सूर्यादि सूर्यादि नवग्रहेभ्यो नमः। नवग्रहण्य दो। इदं जलं। ओम सूर्यादि। ओम सूर्यादि। नवगणेभ्यो नमः। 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 अच्छा तो फिर से इदमाक्षतम। ओम सूर्यादि। ओम सूर्यादि। नवग्रह। नवग्रह। ये नमः। नमः। नम दुर्वादलम। दुर् नम दुर्वादलम। ओम। ओम सूर्यादि। सूर्यादि। नवग्रह। नवग्रह। भ्यो नमः। भ्यो नमः। इदं इदं चन्दन इदमानुलेपनम। इदमानुलेपनम हल्का सा दिल लगा के उसमें अच्छी देखना। इदमानुलेपनम। कुछ किया? क्या किया? इदमानुलेपनम। सूर्यादि नवग्रह। सूर्यादि नवग्रह। भ्यो नमः। भ्यो नमः। दूटा के फूल का अलग अलग हल्का सा। इदं पुष्पम। इदं पुष्पम। पुष्प तो हाथ दोनों जोड़ के लो फूल। इदं पुष्पम सूर्यादि। इदं पुष्पम सूर्यादि। नवग्रह भ्यो नमः। ऐ मदन छी। चलिए। धूप दीप। धूप। तांबूल। तांबूल। यथा विधि नाना विधि नैवेद्य सूर्यादि नवग्रह भ्यो नमः। फिर इसको रखो। ठीक है लो। इदमाक्षतम। सूर्यादि नवग्रह भ्यो नमः। एतानि पुष्पाणि। एतानि दोनों अक्षर एक पुष्पाणि सूर्यादि नवग्रहेभ्यो नमः। इदमाचमनीयम्। सूर्यादि नवग्रहेभ्यो नमः। चलो अगले का। अगला। ओम इंद्रादि नमः। अब लिखो अगला अगला लो फिर से। ओम। नहीं ऐसे नहीं होता। अरे जल्दी करो बाद में सीखना वापस। लो अच्छा लो। ओम इंद्रादि दस दिक्पाला। इंद्रादि दस दिक्पाला। या गच्छता। या गच्छता। या तिष्ठता। या तिष्ठता। अब ये लो। एतानि। एतानि। पादार्घ। पादार्घ। पादार्घ चम्य। चम्य। आसन अस्नान्य। अस्नान्य। पुनराचमन्यानि। पुनराचमन्यानि। ओम। ओम। इंद्रादि दस दिक्पाले। इंद्रादि दिक्पाले। भ्यो नमः। भ्यो नमः। अरे आप पकड़ना सीखे कोनो होना हमरा नहीं बुझल छै तो ये बार बार नीचे गिर जा रहा है। अच्छा तो कुछ हटा दे वहाँ पर कुछ टाइप कर नहीं हो कुछ जरूरी नहीं को ही रखनी चाहिए। कोई फर्क नहीं। इदमाक्षतम। इदमाक्षतम। इदमक्षतम। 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 हाँ इदमक्षतम। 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 ओम। ओम। इंद्रादि। इंद्रादि। दस दिक्पालेभ्यो नमः। नमः। दे जल ले। इदं। इदं। स्नानीयं। स्नानीयं। सूर्यादि आदि नहीं इंद्रादि। इंद्रादि। दस दिक्पालेभ्यो नमः। नमः। फिर से चलो। इदमाचमनीयं। इदमाचमनीयं। ओम ओम इंद्रादि इंद्रादि 10 दिक्पालेभ्यो नमः। दिक्पालेभ्यो नमः। अपने चंदन में चंदन, अरे फूल से, फूल बोले। हाँ फूल दोनों उसमें चल, उधर है उधर उधर वो चंदन। हाँ इदमनुलेपनम। इदमनुलेपनम। ओम ओम इंद्रादि 10 दिक्पालेभ्यो नमः। नमः। ठीक है। उसके बाद अब ये इदम दुर्वादलम। एक दुर्वादल है। इदम दुर्वादलम। अरे दो ले ले भाई, इसी में रखना है। हाँ अक्षत वाले में रख ले। इंद्रादि इंद्रादि इदम दुर्वादलम। इदम दुर्वादलम। ओम ओम इंद्रादि इंद्रादि 10 दिक्पालेभ्यो नमः। नमः। ऋषि सिंदूर, इनका नहीं पता इनका। हाँ ठीक है, आप बोलो। इदम पुष्पम। इदम पुष्पम ओम इंद्रादि 10 दिक्पालेभ्यो नमः। दोनों हाथ से बेटा ऐसे करें। बेटा जल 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 इदम आचमन्यम। इंद्रादि 10 दिक्पालेभ्यो नमः। एतानि पुष्पाणि, एतानि पुष्पाणि इंद्रादि 10 दिक्पालेभ्यो नमः। इदं पुष्पम् इंद्रादि 10 दिक्पालेभ्यो नमः। धूप दीप तांबूल यथाविधि नैवेद्यानि इंद्रादि 10 दिक्पालेभ्यो नमः। नाचमन्यम नाचमन ऐसा दीपो इंद्रादि 10 दिक्पालेभ्यो नमः। हो गया, ठीक है। अब आ जाओ, ठीक है। आप लोग कूस पकड़ो, कूस ले, नहीं तो अठी तो रखने चाहिए ना। उसको कहिए तो पुष्पो वाले अक्षत। ओम आगच्छ हे महादेवी सर्वाभरण भूषिते क्रीडिमानं मया पूजां गृहाण परमेश्वरी इत्यावय देव्या हृदये अनामिका जुष्टाभ्यां ओम मनोज्योति जुष्टामजस्य बृहस्पतिर्यज्ञ अंतनो त्वरिष्टं यज्ञ समीमं दधातु विश्वदेवास यः माद्यन्तामुं प्रतिष्ठ। ओम ह्रीं भूर्भुवस्व भगवती श्री सरस्वती या गच्छ या तिष्ठ यः सुप्रतिष्ठिता भव। वहीं पे डालो। अब लिखो ओम तरुण शकल बिंदु बिभ्रतो शुभ्र कांति कूच वन्दितांगी शनिश्लना सीताजे निज कर कमल उद्यलेखा लेखनी पुस्तक श्री सकल विभव सिद्धे पातु वाग्देवता। ओम। स्वागत। स्वागत। मनु मनु गृहीतोऽस्मि। गृहीतोऽस्मि। सुस्वागतमिदं। सुस्वागतमिदं। शुभं। शुभं। प्रसन्न। प्रसन्न। भव देवेशी। भव देवेशी। कृपां कुरु। कृपां कुरु। हरिप्रिये। हरिप्रिये। इदं स्वागतम्। इदं स्वागतम्। भगवत्यै। भगवत्यै। श्री सरस्वत्यै नमः। श्री सरस्वत्यै नमः। ओम। ओम। पाद्यं। पाद्यं। गृहाण। गृहाण। देवेशी। देवेशी। सर्वदुःखात्। सर्वदुःखात्। हार्गं। हार्गं। प्रायस्य। प्रायस्य। वरदे देवी। वरदे देवी। नमस्ते। नमस्ते। भगवत्यै। भगवत्यै। इदं। इदं। पाद्यं। पाद्यं। भगवत्यै। भगवत्यै। श्री सरस्वत्यै। श्री सरस्वत्यै। नमः। नमः। दूरे अक्षत। इदं दुर्वाक्षतं समायुक्तं गन्धपुष्पं तथा परं शोभनं सन्पात्रं देवी गृहाण नमः। मातरं जल लो। इदमर्घ्यं ओम जलं च शीतलं स्वच्छं नित्यं शुद्धं मनोहरं स्नानार्थं ते प्रयच्छामि बागेश्वरी प्रगृह्यतां। क्या है? फिर से जल दो। इदम स्नान्यं ओम सरस्वती भगवती देव्यै नमः। ओम शुक्ल पर्वत देवी नूतन सुमनोहरं मया निवेदितं भक्त्या ऋषि ओइठाम एगो देखी त ललका कपड़ा छै ओहिना से मने आते रत्नमेतम प्रगेतम जले दे देबे त इदम बोल इदम शुक्ल मैं कहां इस यही देखता इदम इदम शुक्ल हां इदम शुक्ल वस्त्रम वस्त्रम भगवत्ये सबटा नींद आइ तोरा आबिएटा जेतौ। भगवत्ये श्री सरस्वत्यै नमः। कपड़ा दो ये ओम शरीरं जानामि ज्येष्ठां चैव सरस्वती मां रक्ष सर्वतो देवी गंगानेतां गृहाणे च। और हाथ है कल ना जब पापा पूजा करते हैं मैं पूजा करती हूँ तो देखा भी करो कि ऐसे करके ऐसे करके ऐसे करके हाँ ऐसे सामने मुझे ऐसे ऊपर में नहीं तो चंदन चंदन जल्दी से लो। श्रीखंड चंदम श्रीखंड चंदम ओम श्री ओम भगवते श्री सरस्वती नमः। अब रक्त चंदन लो, ये लो इससे लाल वाला चंदन। इधर रक्त चंदनम ओम रक्तानुलेपनम देवी स्वयं देव्या प्रकाशितं तद्गृहाण महाभागे शुभं देवी नमस्तुते। इदं रक्तचन्दनम् ओम भगवत्ये श्री सरस्वती नमः। अब ये लो, इससे इसमें सिंदूर मिलाओ। अरे निकालो निकालो यहाँ का साइड से। ओम सिंदूरम सर्वसाधूनां भूषणाय विनिर्मितं गृहाण वर्धे देवी भूषणानि प्रयच्छामि। इदं सिन्दूराभरणं ओम भगवते श्री सरस्वती नमः। अच्छा ऋषि ऋषि दोनों तीनों पर्स में देखना, ऐसा एक मंगलसूत्र जैसे होगा वो भी ले आना, ले आना जाकर। हाँ देख ले पर्स में, तब तक अक्षत ले। ओम अक्षत धान्य जल देवी ब्रह्मणा निर्मितम प्राणदान सर्वभूतानां गृहाण वरदे शुभे इदमक्षतम् ओम भगवते श्री सरस्वती नमः। फिर से पुष्प ओम पुष्पम मनोहरम दिव्यम सुगंधम देवी निर्मितम दिव्यम अद्भुत माघेयम देवी प्रति गृहाता एतानि पुष्पाणि। ओम अमृत भवम श्री वृक्ष शंकर सदा प्रिय पवित्रं पर्यच्छामि सर्वकामार्थ सिद्ध्यै। ओम ओम भगवते श्री सरस्वती नमः। जय ऋषि, वही गेट पे ही है, देखो पर्स तीन चौथे अभी क्या अच्छे साइड साइड में आगू ले। बेलपत्र तो नहीं है, अच्छा प्रिय एकदम बेलपत्र। ओम भगवते श्री सरस्वती नमः। दुर्वा दुर्ले इदम दुर्वादलम ओम भगवती श्री सरस्वती नमः। ओम सूरज, इतना सारा फूल ले ले, माला तो बनाए नहीं है, बाद में साइड में रखना भी चल। इधर पुष्प मार्गम ओम भगवती श्री सरस्वती नमः। ओम वनस्पति वहाँ जाते पढ़ाई से तो बीच में चलो ठीक। ओम वनस्पति जो जल जल हाथ। ओम वनस्पति रसो दीजो गंधाभ्य सुमनोहरा मया निवेदितो भक्त्यां धूपो अयं प्रतिगृह्यते। धूप एस धूपा ओम भगवते श्री सरस्वती नमः। ठीक है, अब ले ओम, फिर हाथ बोले ना जल। ओम अग्नि ज्योति रवि ज्योति चंद्र ज्योति तथैव च ज्योतिषा मुखो देवी दीपो अयं प्रतिगृह्यता। एस दीपा ओम श्री भगवती सरस्वती नमः। ओम परमानंद। परमानंद। इसलिए स्वर्गन परिपूर्ण दिगंबरम गृहाण सौरभम दिव्यम कृपयाम जब जम के इधर सुगंधित द्रव्य ओम ओम भगवते श्री सरस्वती नमः। ओम नैवेद्यं निवेद्यं घृत संयुक्तं वेदसंयुक्तं नाना रस समन्वितं मया निवेदितं भक्त्या गृह्णातु सुपूजिते एतानि नानाविधि नैवेद्यानि धूपदीप ताम्बूल यथाविधि नानाविधि नैवेद्यम्। ओम श्री सरस्वती भगवते नमः। अब लड्डू ये बूंदी उसका होगा। और ओम अरे हाँ थोड़ा ओम मोदकम ओम मोदकं स्वादुम साधुं रुचिरं रुचिरं कर्पूरादिभिर्निर्मितं मिश्रं मिश्रं नानाविध द्रव्ये जिज्ञासु भुज्यताम्। एतानि मोदकानि एतानि ओम ओम भगवती श्री सरस्वती नमः। तो जाओ जाओ ऐसा लेके नहीं चला, ऐसे नहीं। अब फल फूल ओम ये सब जो है जो ना तुम हाथ में लो। ओम फल मुलानी नहीं हाथ में लो नहीं है। ओम फल मुलानी सर्वाणि ग्राम्यारण्यानि यानि च नानाविध सुगन्धिनानि गृहा देवी यथा सुखं एतानि नानाफलानि ओम भगवती श्री सरस्वत्यै नमः। ठीक है। ओम कर्पूरादि द्रव्याणि सुगन्धिने महेश्वरी गृहाण जगतां नाथे करद्वनेत्वे नम करुणांशम ओम भगवती। ऋषि ऋषि बॉक्स में जो चूड़ी है दो चूड़ी है बॉक्स वो जो काला काला डिब्बा है उसमें से दो चूड़ी है। तब तक चला नहीं जब तक। ओम आमोद वस्तु सुरभि मया भक्त्या निवेदितम्। फिर से जल ले। इदमाचमन्य ओम भगवती श्री सरस्वती नमः। ठीक है। ये जो पान का पत्ता है वो ये करना है। अरे वो हाथ में इदम ताम्बूलम ओम भगवते श्री सरस्वती नमः। खाना अच्छा खासा खाना ये शायद मैंने लगा दिया। काम क्या देवी मैं अगर इधर इधम अलता ये अलता अलता इदम देवी नम ओम भगवते श्री सरस्वती नमः। मेरा तो ध्यान ही नहीं है वो मंगलसूत्र वाला कहाँ है। द्रव्यं श्री ओम इदं पुष्पार्थ द्रव्यं भगवती श्री सरस्वती। हाँ ठीक है। ओम प्रार्थना उसी को रख दिया। चलो ठीक। अब आ जाओ। अब आगे लक्ष्मी पहले ध्यान टीका तो टीका वाला नहीं आता सब लगा दो। चलो अच्छा लो। ओम पहले पहले ध्यान पहले हाथ जोड़ पहले हाथ ओम सप्त कांचन आकाशम द्विभुजम लोचनम कटाक्ष विशोक द्याप्यम लोचनम शुक्लांबर परिधानम सिंदूर। सिंधु तिलकोज्ज्वाला शुक्ल पद्मासन गता ध्याये नारायण प्रिया ओम मनुज्योतिर्त्याद्य ओम ह्रीं क्लीं भूर्भुवस्सुः भगवती श्री लक्ष्मी या गच्छ या तिष्ठ। साइड में देख, जल ले। इदमाचमन्यम ओम भगवते भगवते श्री लक्ष्मी लक्ष्मीये नमः। फिर से अक्षर इदमाक्षतम ओम श्री लक्ष्मीये नमः। के बाद जल ले। इदमाचमन्यम ओम श्री लक्ष्मीये नमः। फिर से ले जल ले। इदमास्नान्यम पुनरमाचमन्यम श्री भगवते लक्ष्मीये नमः। पुष्प ले। इदं पुष्पं श्री भगवती लक्ष्मी नमः। चल उसके बाद चंदन ले, चंदन ले। इदमानुलेपनम श्रीकांतनम श्री भगवती लक्ष्मी नमः। चंदन इदम रक्त चंदन ले लेना, वो दूसरा लड़का चल लेना का। इदम रक्तचंदनम श्री भगवती लक्ष्मी नमः। इदम सिंदूराभरणम श्री भगवती लक्ष्मी नमः। अब ले पुष्प ले। एतानि पुष्पाणि श्री लक्ष्मी भगवती लक्ष्मी नमः। आपने कब बोला? आपने बस हाथ जोड़ के ऐसे डालने बोला, ऐसे डालना तो पुष्पांजलि पुष्पांजलि श्री लक्ष्मी नमः। धूप दीप तांबुल काव्य नानाविध लक्ष्मी नमः। अलग अलग ऋषि क्या आई बैठी करके आप जैसे गणपति जी का जैसे देखा है। कभी यूज कर लेते हो क्या यूट्यूब? क्या देना है अब अगला अब आ जाओ गणेश जी को ध्यान। ओम अच्छा ले हाथ में। लंबोदरं महाकायं गजवक्त्रं त्रिलोचनं सर्वदेवमयं देवं पार्वतीनन्दनं भजे। ओम मनुज्योतिरिति ओम ह्रीं भूर्भुवस्सुः गं गणेश या गच्छ या तिष्ठ। हाँ दिमाग के में रख लो और जगह फिर अच्छा ले पहले जल ले। इदम जलम पहले जल। इदम जलम क्या? ओम गं गणेशाय नमः। इदम अक्षतम ओम गं गणेशाय नमः। इदम पुष्पम श्री गं गं गणेशाय नमः। इदम अक्षतम गं गणेशाय नमः। दुई दुई दिले जल्दी से। इदम दुर्वाकलम गं गं गणेशाय नमः। फिर से इदम इदमानुलेपनम लेकिन अरे जो इदमानुलेपनम माने ये चानस लेना चानस लगा। इदमानुलेपनम गं गं गणेशाय नमः। इदम रक्तचंदनम रक्तचंदन नम रक्षानम गं गं गणेशाय नमः। इदम जैसे जल इदमाचमन्यम गं गं गणेशाय नमः। फिर चले इदमास्नानन्यम श्री गं गं गणेशाय नमः। फिर उसके बाद फिर से जल ले। धूप दीप नाना विधि नैवेद्य ये उनका नैवेद्य है। गं गं गणेशाय नमः। पुष्पांजलि फिर से धूप दीप नाना विधि नैवेद्य ओम गं गं गणेशाय नमः। फिर से पुष्प जल निकले। अरे बोलो ये हुआ तो ओम एक दंतम महाकाय और एक दंतम महाकाय महाकाय लंबोदर गजानन विघ्ननाशकरं देव हे अम्बा। इस पुष्पांजलि ओम गं गं गणेशाय नमः। आवाज आ रही ये दो हो गया। फाउंटेन पेन का संस्कृत में नाम क्या है? तुम लोग जल्दी से मुझे बताओ। फाउंटेन पेन का संस्कृत में नाम क्या है? पानी है, मुझे क्या पता, मैं फाउंटेन पेन की बात कर रही हूँ। 5 मिनट का ज्ञान दे रही हूँ मैं, कल तक पुस्तक की पूजा करवा रही हूँ, ठीक है? आप सब यहाँ से हटा दें। ऋषि नहीं, सब शायद ले थोड़ा किताब की पूजा कर रही हूँ। क्या नहीं फाउंटेन पेन का बोली हूँ नहीं, अभी मैं बताऊंगी थोड़ी देर बाद। ओके ठीक है। ओम इदमाक्षतम ओम पुस्तकेभ्यो नमः। इदं जलम ओम पुस्तकेभ्यो नमः। इदं पुष्पम ओम ओम पुस्तकेभ्यो नमः। इदं चन्दनम ओम पुस्तकेभ्यो नमः। एतानि पुष्पाणि ओम पुस्तकेभ्यो नमः। इदमाक्षतम ओम पुस्तकेभ्यो नमः। धूप दीप तांबूल यथाविधि नानाविधि नैवेद्य ओम पुस्तकेभ्यो नमः। अब आ जाओ लेखनी पेन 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 की पूजा होगी। चलो पेन की पूजा कर, ठीक है, मन से कर। ये तो सिंपल पेन है ना यो। चलो फाउंटेन पेन का संस्कृत होता है संसिक लेखनीय। संसिक लेखनीय संसिक लेखनीय धारा लेखनी तो सिंपल पेन का नाम, ठीक है। अब ओम अस्य धार पात्राय नमः। ओम इदमाक्षतम् ओम लेखन्यै नमः। इदं जलम् ओम लेखन्यै नमः। हे सरस्वती माता जो ज्ञान इदं चन्दनं लेखन्यै नमः। एक पुष्पाणि ओम लेखन्यै नमः। ओम चंदन से दे दे। ओम श्री लेखन्यै नमः। इदमक्षतम् ओम श्री लेखन्यै नमः। ओम श्री लेखन्यै नमः। एतानि एतानि पुष्पाणि ओम श्री लेखन्यै नमः। ठीक है। इसी एक छोटा सा जो प्लेट है वो लेके आरती करेंगे। हो गया। श्री लेखन्यै नमः। हो गया। लेकर आना है जल्दी से। लेकर नहीं आया था इसलिए बोला मैं। हाँ। क्या खानदान वाला लेके आना बस। इसे भूल गया ना। कौन कर रहा है? सरस्वती वाला जी सब भगवान के विसर्जन देखा जाता है ना। ये सब कर लेते हैं। चलो अब आ रहे हैं। हाँ क्या गुलाल जितने टाइप कर दे उसने बोला जो लाया उसने छोटका प्लेट को एगो जे छै एने जे पित्तर जके छै ओ धोला भैया की करू सही बात नहीं। पूजा करवा जो नींद आबि रहल छै। मैंने तो बोला जल्दी जल्दी ले ले जल्दी ले जल्दी। रुई रुई कौन सा रुई रुई वहाँ वही मछली दे करी ना गोल बना दे। शुरू हो गई रुई। चलो चलाओ चलाओ नहीं ये बता मैं मेरा जला एक एक करके डालना, एक डालना कर्पूर में यहाँ डाली रहूंगी और बार बार डालते रहना। एक जैसे खत्म होने लगे फिर से डाला जाए। जब ये खत्म होने लगे तब देते रहना एक एक करके, नहीं तो बहुत ज्यादा हो जाता है। ठीक है जला के अब कह रहा है ओम घंटी छी ओम कर्पूर बाएं हाथ से घंटी भी बजता है। अभी एक बार हेलो वादिं संयुक्तं वाहिना दीपितं च यत् निराजनं च देवेशी गिरियतान् जगदम्बिके एष कर्पूर दीपा सार्ववासावान सपरिवार भगवत्यै श्री सरस्वत्यै नमः। ततो अभियान्य ओम यथा न देवो भगवान ब्रह्मा लोकपितामह स्वां परित्यज संतिष्ठे तथा त्वं वरदा भव। वेदा सर्वाणि शास्त्राणि नित्यगीतादिकञ्चयत् न विहीनं त्वया देवी तथा मे सन्तु सीतया। लक्ष्मी मेधा धरा पुष्टिर्गौरी तुष्टि प्रभाधृति एतानि पायि। तन्विष्टा सरस्वती। उसको फिर नीचे रखो, वही वही सामने में रखो। आसन को हटाओ, रखो यहाँ, एक एक करके देते रहो। अब आगे बोलो, आगे लिखो। पुष्पांजलि, पुष्प लो, अंजलि में पुष्प लो, पुष्प लो, आगे लो। ओम ओम सामे वसतु वसतु जीवायां जीवायां वीणा पुस्तक धारिणी मुरारी वल्लभा देवी देवी सरशुक्ला सरस्वती सरस्वती नमो हरिप्रिये नित्यं नित्यं सरस्वती सरस्वती नमो नमः। नमो नमः। वेद वेद वेदांत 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 विद्या विद्यां देहि देहि नमस्तुते नमस्तुते। ओम विशद कुसुम कुसुम तुष्टा कुंडली कोपविष्टा धवल धवल वसनवेशा मालती केशा शशधर करवर्णा सुभ्रजा तुंगहस्ता जयति जीत समस्ता भारती वेणुहस्ता यन्मया भक्ति योगेन पत्र पुष्पम फलम जलम निवेदितं च नैवेद्य गिरानु अनुकम्प्य मंत्रहीन क्रियाहीन भक्तिहीन सुरेश्वरी यत्पुष्टं मया देवी परिपूर्णं तदस्तु मे। यदक्षर पदभ्रष्टं मात्राहीनं च यत् भवेत् तत्सर्वं क्षम्यतां देवी कश्चिमे निश्चलो मनः। अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोऽयमिति मां मत्वा प्रसीद परमेश्वरी। आह्वानं न जानामि विसर्जनं पूजां विधिं न जानामि क्षम्यतां परमेश्वरी। परमेश्वरी बागेश्वरी जगन्माता सचिदानंद गृहे ग्रहाचार्य विद्या प्रसीद परमेश्वरी। सापराधो अस्मि शरणं प्राप्तस्तोकं जगदम्बिके इदानीमनुकम्प्योऽहं यथेश्वरी यथेश्वरी तथा कुरु। ओम ओम ह्रीं सरस्वती। दो अब जो है सब मंत्र पढ़ते रहेगा और सब ऐसे ऐसे करते रहेगा। लेकिन गर्म हो गया तो कैसे होगा? एक बड़ा स्टील वाला लेके आना। चलो सब खड़े हो जाओ और श्लोक पढ़ते रहना और ये आखिरी बल्कि से दूसरा थाली लिया उसमें डाल के इसको करना है। बड़ा से बाकी खड़े हो जाओ। ऐसे ले आओ दे दो वही अहमदाबाद लोकल। चलो करके पहले बाकी झूठ करी करते शुक्ला शुक्ला सब बोलते जाओ, सब हाथ जो पर मोबाइल हटा जल्दी फटाफट सब शुरू हो जाएगा। एक अरे एक ही दे दिया ना, अभी अभी चल रहा है ना, मैं जब बोलूँगी तब। शुक्ला वर्ग विचार जगन व्यापिनी दीना पुस्तक धारणी भाईदान जाग्या। अंधकार पहाड़, हस्ते अस्फाटित मालिका वृद्धति पद्मासने संस्थितान वंदे परमेश्वरी भगवती बुद्धि प्रदान शारदम या कुंदन तुषारहार धवला या शुभ्र वस्त्रावृता या वीणा वर दंडमंडित करा या श्वेत पद्मासना या ब्रह्मा च्युत शंकर पवित्र देव सदा वंदिता सामा पातु सरस्वती निशेष जाज्ञापा युक्त चतुर्भी अस्फटिक मणि व्याक्षमालांधा हस्तेन कर्ण पद्मं सीतमती शुकं उद्गम चापरे पाषण हीरा मुकुंद स्फटिक मणिमान भासमाना समाना सामे वादे च तथन निवसतु वंदने सर्वदा सुप्रसन्ना ह्रीं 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 हृदय बीजे शशि रुचि कमले कल्पित शोभे भद्रे भव्यानुकूले शुभमति वर्धे मंदाग्रिक पद्मे पद्मे पद्मोपविष्टे प्रणत जन्मनो मोद संपाद्यत्री प्रोत फुल नुकुले हरिहर नमिते देवी संसार सारे एंग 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 जापि तुझे हिम रुचि मुकुले वल्लकी जगहस्ते मातर मातर नमस्ते दोहा दोहा जगदान देहि बुद्धि प्रशस्ता विद्ये वेदांत वेद्ये श्रुति परिपठिते मोक्षदे मुक्ति मार्गे मार्गातीत स्वरूपे भव मम वरदे सारदे शुभ्रहारे धिन धिन कपड़ा कपड़ा ध्यान रखे तू कराओ ध्यान रखे ठीक अघी मोती नाना दी नित्य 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 निमिते मुनि दंडमिते उतने वे पुराने पुण्य पुण्य प्रभावे हरिहर नमिते उन तत्व स्वरूपे मातर मात्रानुवंतत्वे मती मती माधव प्रीतिनादे क्लीं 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 सुस्वरूपे। दूरितम पुस्तक वग्रहस्ते संतुष्टा काचिते अस्मितमुखी सुभगे जिरमानी अस्तमनीय मोहे मुक्त प्रबोधे मम कुरु कुमति। पुण्य प्रभावे हरिहर नमिते पुण्य स्वरूपे माता माता पति पति माता प्रीति लागे क्लिंग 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 सुस्वरूपे ग दूरितम पुस्तक नग्रहस्ते संतुष्टा काचिते स्मित मुखी सुभगे सिमरनी अस्तमनीय मोहे मुक्त प्रबोधे मम कुरु कुमति भांत विद्वान स्मृत्य गिरगो बाघ भारती कवि धृत रसे सिद्धि दे सिद्धि साध्य सोम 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 शक्ति बीजे कमला भव मुखाम्बोज मूर्ति स्वरूपे रूपे रूप प्रकाशे सकल गुणमय निर्गुणे निर्विकल्पे फुले नय सूक्ष्मे विदित विभवे जाति विज्ञान तुष्टे विश्वे विश्वांतराले सकल गुणमय निष्कले नित्य शुद्धे श्रीं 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 अस्तोमि वाहन मम खलु रचना मा माँ मे दुःखं कदाचित् क्वचिदपि दृश्ये पुस्तके व्याकुलं त्वं शास्त्रे वादे कवित्वे प्रसरतु मां प्रसरतु देवास्तु कुंठा कदापि इत्येतत् श्लोकमुखे प्रतिदिनं अशुचि अस्तोति यो भक्ति नम्रो वाणी वाचस्पत्यर्ये विदित विभवो वाक्य तत्त्वार्थ वेता स साधिष्ठार्थ लाभो सुतमिवं सतत सा च देवी सौभाग्यं तस्य लोके प्रसरतु कविता विघ्नवास्तं प्रयातु निर्विघ्नं तस्यां विद्या प्रभवति सततं चासु ग्रंथ प्रबोध कीर्ति त्रैलोक्य मध्ये निवसति वर्धने सादा तस्य साक्षात् दीर्घायुलोक पूज्या सकल गुण निधि संततं। राजमान्यो वाग्देव्या संप्रसादात् प्रसादात् त्रिजगति बीजो जायते तस्य साक्षात् ब्रह्मचारी व्रती मौनी त्रयोदश्यां अहर्निशं सारस्वती जना पाठात् भवेत् इष्टार्थ भवान पक्षद्वये त्रयोदश्याम् एकाविंशति संख्यायाम् अविच्छिन्नं पठ्याद्यस्तु सुभगो लोकविश्रुतः वाञ्छितं फलमाप्नोति सन्मात्रेण भवति न संशय। हो गया। या कुंदेन तुषार हार धवला या शुभ्र वस्त्रावृता या वीणा दंड मंडित करा या श्वेत पद्मासना या ब्रह्मा शिव शंकर भवितविद दैवै वंदिता सामा पातु सरस्वती निशेष जाज्ञापः। Yeah, I don't need to pass it on. You keep it. Bhagwati को कौन देती अब हो गया यही कर्पूर दऽ दै छी, कर्पूर दऽ देली, बुझ जाएगा। मम्मी हाँ हाथ पे लगा नहीं, लगा छोड़ दिया। अब सब ना हाथ जोड़ के भगवान को प्रणाम करो। थोड़े ये साइड से ये खाना कौन कौन नहीं खाया? सबने खाना नहीं खाया? देखिए तो थोड़ा थोड़ा भगवान के तो खाया ना। हाँ तो नहीं करेगी। अरे नमक में नहीं खाया, क्या खाइए? मैंने ब्रेड खा लिया तब मैंने दोनों खाया। ब्रेड खाया नहीं, ब्रेड खाया। अरे खाया है कुछ तूने खाया क्या? नहीं खाया ले यहाँ साइड से खा लिया मैंने। सबको खाया था। तूने खाया? तुमने खाया कुछ? इसने बोला माता नहीं चाय पी थी। वो भी खाई थी, चाय की चौथी है। तूने भी नहीं खाया ना? खा लिया। तुमने खा लिया? इसने नहीं खाया, वो तो बस 4 बच्चों ने नहीं खाया। हाँ तो चलो पूजा ये नहीं खाना जगह। आज बारिश इतना हो रहा है, अरे छूट गई तो धूप कहाँ हुई? धूप भी हो गई। कैसे जाऊंगी मैं पार्क, यही सोचते तो थी। सरस्वती माता बुद्धि बच्चा बुद्धि तो है नहीं किसी के पास। तूने अपने भाई तो किससे देखा पूजा में आया कि नहीं? तो कैसे निकलेगा? तो वही तो करो। क्यों कुछ कोई है यार, अरे कोई है बोलने में ना। यहाँ क्या है? अच्छा है ना? पूजा हो गया तब आया, देख लिया ना, यही बोला क्या है? हकीकत। ये है ना ये। अब कोई बात नहीं, वो तुम जानते रहते हो। कोई बात नहीं। बोला था जल्दी आने के लिए। बंद कर क्यों नहीं है? बंद कर दो क्यों नहीं है?